ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्तिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं पठन्तः स्मः। अस्य ग्रन्थस्य वैदिकप्रकरणस्य तत्र अष्टमस्य अध्यायस्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र सर्वादौ वयं सूत्रं नाम विगतपाठे आरब्धं सूत्रं प्रतिश्रवणे च तस्य उदाहरणं पठितवन्तः, उदाहरणानि दृष्टवन्तः। तत्र उक्तं वाक्यस्य टेः प्लुतः अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये च गां मे देहि भोः हन्त ते ददामि नित्यशब्दो भवितुमर्हति इति तत्र प्रतिज्ञानार्थे दत्तकिमात्था इति श्रवणाभिमुखे क्रमशः उदाहरणानि दृष्टानि। ततः अनुदात्तं प्रश्नान्ताभिपूजितयोः इति सूत्रं पठितम्। अनुदात्तः प्लुतः स्यात् दूराद्धूतादिषु सिद्धस्य प्लुतस्य अनुदात्तत्वमात्रमनेन विधीयते। अग्निभूता इपटा उ अग्निभूते पटो एतयोः प्रश्नान्ते टेरनुदात्तः प्लुतः शोभनः खल्वसि माणवका इति प्रश्नान्ते अभिपूजितार्थे च उदाहरणद्वयं दृष्टम्। ततः अग्रे सूत्रं पठितं चिदिति चोपमार्थे प्रयुज्यमाने इति। तत्र वाक्यस्य टेः अनुदात्तः प्लुतः स्यात् यदि चित् इत्येतस्य उपमार्थकस्य प्रयुज्यमानत्वं वाक्ये दृश्यते तदा। तत्रोक्तं वाक्यस्य टेरनुदात्तः प्लुतः अग्निश्चिद्भायात् अग्निरिव भायात् इति उदाहरणं दृष्टम्। उपमार्थे किं कथञ्चिदाहुः प्रकृते उपमार्थत्वं नास्ति। प्रयुज्यमाने किम् अग्निर्माणवको भायात् तत्र चिदिति न प्रयुक्तं वर्तते, उपमार्थः यद्यपि अस्ति। ततः अनन्तरं सूत्रं पठितम् उपरि स्विदासीदिति च नाम उपरि स्विदासीदित्यत्र वाक्ये टेः प्लुतः अनुदात्तः स्यात्। प्लुत अनुदात्तः इत्यनेन विहितः, प्लुतोऽनुदात्तः विहितः। उपरि स्विदासीत् इति उदाहृत्य ततः उक्तम् अधः स्विदासीदित्यत्र तु विचार्यमाणानाम् इत्युदात्तः प्लुतः। ततः सूत्रं पठितं स्वरितमाम्रेडिते सूयासम्मतिकोपकुत्सनेषु स्वरितः प्लुतः स्यादाम्रेडिते परे असूयादौ गम्ये असूयायाम् अभिरूपकतन्ते आभिरूप्यं सम्मतौ अभिरूपकशोभनोऽसि कोपे अविनीतक इदानीं ज्ञास्यसि जाल्म कुत्सने शाक्तिकरिक्ता ते शक्तिः इमानि उदाहरणानि दृष्टानि। ततः अग्रे सूत्रं पठितं क्षियाशीः प्रैषेषु तिङाकाङ्क्षम् इति। आकाङ्क्षस्य तिङन्तस्य टेः स्वरितः प्लुतः स्यात्। आचारभेदे प्लुतः स्याद् एतदनन्तरं पूर्णविरामः वस्तुतः अपेक्षितः। ततः प्लुतः स्यात् आचारभेदे अर्थात् उदाहरणानि इति भावः।
आचारभेदे उदाहरणमुच्यते इति भावः। रथेन स्वयं रथेन याति उपाध्यायं पदातिं गमयति धूर्तः। नाम अत्र एषः आचारः नास्ति, आचारभेदोऽयं। प्रार्थनायां पुत्रांश्च लप्सीष्ट धनं च तात, ततः प्रैषे अर्थात् व्यापारणे कटं कुरु ग्रामं गच्छ, ततः उक्तवान् आकाङ्क्षं किं दीर्घायुरसि अग्निदग्नीन् विहर। अत्र तिङ् आकाङ्क्षं न वर्तते, तिङाकाङ्क्षत्वं नास्ति इति कृत्वा प्लुतः अपि न भवति, स्वरितः प्लुतोऽपि न भवति इति भावः। ततः अनन्त्यस्यापि प्रश्नाख्यानयोः इति अग्रिमं सूत्रम् अस्माभिः पठितं। सूत्रस्य अर्थः दृष्टः। अनन्त्यस्यापि पदस्य टेः प्लुतः टेः स्वरितः प्लुतः एतयोः, नाम एतयोः अर्थयोः गम्यमानयोः। ततः अगमाः पूर्वान् ग्रामान् इति उदाहरणं पठितं। सर्वपदानाम् अयं, नाम तत्र सर्वेषामपि पदानाम् अयं स्वरितः प्लुतः भवति इति भावः। आख्याने अगमान् पूर्वान् ग्रामान् इति। इति उदाहरणानि दृष्टानि। ततः सूत्रं पठितं प्लुता वै च इदुतौ। दूराद्धूतादिषु प्लुतः विहितः तत्रैव ऐचः प्लुतप्रसङ्गे तदवयवौ इदुतौ प्लवेते। ऐतिकायन औपगव चतुर्मात्रावत्र ऐचौ सम्पद्येते इति भाष्येष्टिः। विशिष्टः एषः चतुर्मात्रात्मककालः अयम् ऐच् अत्र सम्पद्यते इति भावः। सम्यक्। ततः एचो प्रगृह्य स्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति सूत्रं पठितम्। अस्य अर्थः दृष्टः। अप्रगृह्यस्य एचो दूराद्धूते प्लुतविषये पूर्वस्यार्धस्याकारः प्लुतः स्याद् उत्तरस्य त्वर्धस्य इदुतौ स्तः इति सूत्रस्य अर्थः दृष्टः। अत्र च परिगणितेषु एव अर्थेषु इदं विधानं। तदर्थं वार्तिकं पठितं। प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्यान्त्येष्वेव इति। एतत् सूत्रम् एतद् वार्तिकञ्च, नाम अनयोः उभयोः अर्थः दृष्टः। उदाहरणानि तु द्रष्टव्यानि वर्तन्ते क्रमशः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। चतुर्मात्राविति ऐचौ समाहारवर्णौ तत्र मात्रा अवर्णस्य मात्रे वर्णो वर्णयोः तत्र ईदूतोः प्लुते कृते तयोस्तिस्रो मात्रा अवर्णस्य चैका मात्रेति समुदायश्चतुर्मात्रेत्यर्थः। नन्वत्रार्थमात्रावर्णस्य अर्धमात्रे वर्णो वर्णस्य वर्णयोः इति मते अर्धचतुर्थमात्राप्यैचौ प्राप्नुतः सत्यं चतुर्मात्रः प्लुतः इष्यते इति भाष्यात् समविभाग एव श्रीयते इति भावः। परिगणनमाह प्रश्नान्ते इत्यादि एतावत् पर्यन्तं व्याख्याभागं वयं तत्र गते पाठे पठितवन्तः। समीचीनं। ततः अयम् अस्माकं क्रमे तत्र वैदिकप्रक्रियायाः अष्टमस्य अध्यायस्य तृतीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् वैदिकप्रक्रियायाः अष्टमस्य अध्यायस्य अस्मत्क्रमे चतुर्थः पाठः तत्र आरब्धः भवति। तत्र अस्माभिः गतपाठे
एचोपरिगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति सूत्रस्य प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्यान्तेष्वेव इति अर्थपरिगणनपरस्य वार्तिकस्य च उदाहरणानि अधुना अत्र विचार्यन्ते। व्याख्याता किं कथयति इति पश्यामः। अनुदात्तं प्रश्नान्ताभिपूजितयोः अनन्त्यस्यापि प्रश्नाख्यानयोः इति चानुदात्तः स्वरितो वा प्लुतः। अभिपूजिते अनुदात्तं प्रश्नान्ताभिपूजितयोः इति पूजितः नाम अभिपूजिते अर्थे इति प्लुतः, क्षन्तव्यम्, इति प्लुतः अभिपूजिते अर्थे। विचार्यमाणे विचार्यमाणानाम् इति प्लुतः। प्रत्यभिवादे शूद्रे इति प्लुतः। याज्यान्ते याज्यान्ते याज्यान्तः इति खलु सूत्रम् इति प्लुतः। नाम एभिः प्लुतविधानं प्रकृते क्रियते इति भावः। सम्यक्। क्रमशः उदाहरणानि पश्यामः। प्रश्नान्ते अगमा पूर्वान् ग्रामान् अग्निभूता इ एवं खलु। विसर्गोत्तरं प्लुतविधानम् उच्यमानं वर्तते एवं खलु। तथैव स्यात् लेखनपरिपाठी इति चिन्तयामः। विसर्गोत्तरं प्लुतविधानं, विसर्गः अपि कश्चन स्वरः एव खलु, तर्हि विसर्गस्यापि प्लुतः भवति इति अवगन्तव्यम् अथवा अवगम्यमानं प्रकृते वर्तते। एवं किल। ततः प्रकृतसूत्रे प्लुतविधानं केन इति चेत् अनुदात्तं प्रश्नान्ताभिपूजितयोः खलु। प्रश्नान्ते इदम् उदाहरणम् उच्यमानमस्ति। प्रकृते तेन अनुदात्तप्लुतविधानं कृतं प्रकृतसूत्रेण। किम्? एचोपरिगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ प्रकृतवार्तिकेन तु अर्थपरिगणनं कृतम् एवं खलु। अतः तत्र अगमः पूर्वान् ग्रामान् अग्निभूता इत्यत्र नाम वस्तुतः अग्निभूते इति भवति। यः अग्निभूते इति यः एच्, तत्र यः अकारः, तस्य अकारस्य प्लुतः आकारादेशः क्रियते, नाम प्लुतविधानं क्रियते। अतः वस्तुतः अत्र अग्निभूता इति वक्तव्यम् उदाहरणे। यतः सूत्रेण किमुक्तम्? अप्रगृह्यस्य एचः अदूराद्धूते प्लुतविषये पूर्वस्यार्धस्य आकारः प्लुतः, नाम प्लुतः सः आत्वेन अत्र लभ्यते इति भावः। अतः आ इति कुतः न कृतः, अथवा उच्चारणगतः एव सः विशेषः वा इत्यपि द्रष्टव्यम्। अतः इति भवेत् वस्तुतः। अस्तु, अग्रिमम् उदाहरणं पश्यामः। अभिपूजिते करोषि पटा उ। वस्तुतः पटो इति भवति सम्बोधने। तर्हि पटो इति ओ इत्यत्र यः अकारः वर्तते तस्य प्लुतः उकारः तथैव अवशिष्यते। अत्रापि पाठभेदः दृश्यते। पटा उ, यतः आत्वमपि प्रकृतसूत्रेण विधीयते खलु, वा न वा? अतः तदपि अवधेयम्। तृतीयः अर्थः विचार्यमाणः अर्थः। प्रकृते अनुदात्तं प्रश्नान्ताभिपूजितयोः इत्यनेनैव प्लुतः। क्व गत उदाहरणे अभिपूजितार्थे। विचार्यमाणे किम् उदाह्रियते? होतव्यं दीक्षितस्य गृह इ। अत्र वस्तुतः गृहा इति भवेत् खलु। आत्वम् आत् इति अपि विधीयते खलु। अतः प्रकृतगृहे इति भवति। तत्र ए इत्यत्र विद्यमानः यः अकारः तस्य आत्वेन प्लुतविधानं भवति। वस्तुतः विचार्यमाणानाम् इत्यनेनैव प्लुतः भवति,
परन्तु अ इत्यस्य एव प्लुतादेशः भवति, तद् एतेन सूत्रेण उच्यते इति भावः। सम्यक्। इ इति तथैव तिष्ठति। अपि च विचार्यमाणानाम् इत्यनेन प्लुतविधानं भवति। कस्य प्लुतविधानं केन रूपेण भवति इति एतत् सूत्रेण, केन सूत्रेण? एचो प्रगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्य हेतुतो इत्यनेन उच्यते इति भावः। तत्र विचार्यमाणे इतोपि तत्र उदाहरणान्तरेण वाक्यांशः एव होतव्यमिति, होतव्यमिति एतदपि अस्ति खलु। तत्रापि प्लुतविधानं दृश्यते, तत्रापि वस्तुतः होतव्या इति भवेत् इति मम भाति द्रष्टव्यं। नाम ह्रस्वत्वेनैव तत्र लेखने प्रयोजनं तु द्रष्टव्यम्। एवं खलु। अस्तु, अग्रिमः अर्थः कः भवति इति चेत् प्रत्यभिवादार्थः भवति। तत्र किम् उदाह्रियते? आयुष्मानेधि अग्निभूते, अग्निभूते इत्येव स्यात् वा? नाम तत्र अग्निभूते, अग्निभूति इति शब्दः मूलतः वस्तु, तस्य सम्बोधने इदं। तत्र सम्बोधने अग्निभूते इति यदा आगच्छति तस्य प्लुतविधानं प्रत्यभिवादशूद्रे इत्यनेन क्रियते, परन्तु प्रकृतसूत्रेण एचो प्रक्रियस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्य हेतुतौ इत्यनेन अ इत्यस्य आत्वेन प्लुतविधानं क्रियते। अतः प्रकृते अग्निभूता इति वक्तव्यम्। ततः याज्ञान्ते स्तोमैर्विधेमाग्नया इ। सम्यक्। याज्ञान्तः इत्यनेनैव प्रकृते प्लुतविधानं भवति, प्रकृतसूत्रेण। वस्तुतः अग्नये इति अस्ति, अत्र सम्यक् अस्ति मूले पश्यन्तु। अग्नये इति भवति खलु, तत्र प्लुतविधानं याज्ञान्तः इत्यनेन क्रियते, परन्तु प्रकृतसूत्रेण अत्र ए इत्यत्र यः अकारः भवति तस्य अकारस्य आत् इति रूपेण प्लुतविधानं क्रियते। स्तोमैर्विधेम अग्न्या इ। सम्यक् इत्यस्ति। वार्तिकेन परिगणनं कृतं खलु, तत् किमर्थं कृतं तत् पृच्छति। परिगणनं किं नाम अर्थाः ये परिगणिताः ततः बहिर्भूतेषु अर्थेषु गम्यमानेषु एतादृशः प्लुतः न भवेत्, तदर्थं परिगणनम् इति भावः। कथयति विष्णुभूते घातयिष्यामि त्वाम्। विष्णुभूते इति कथयति, नन्विदं परिगणनस्य उदाहरणम् अयुक्तं। यावता सूत्रे एव अदूराद्धूत इत्युच्यते, अतएव अत आह अदूराद्धूत इति न वक्तव्यमिति मूले कथयति। अदूराद्धूत इति न वक्तव्यम्। पदान्तग्रहणं तु कर्तव्यं। व्याख्याता ततः पूर्वं कथयति किम्, अन्यार्थम् अवश्यं कर्तव्ये परिगणने तेनैव सिद्धत्वात् अदूराद्धूत इति न वक्तव्यम् इति एषः कथयति। भाष्यादिषु अपि तथा अस्ति वा इति द्रष्टव्यम्। इह मा भूत् भद्रं करोषि गौरिति। भद्रं करोषि गौ इति व्याख्यायां प्लुतः दृश्यते, परन्तु तथा नास्ति खलु मूले। एवं खलु अत्र असर्वनामस्थाने इति प्रतिषेधात् सौ परतः पूर्वपदं न भवति इति। अप्रगृह्यस्य किं शोभने माले, शोभने माले प्रगृह्यसंज्ञा अस्ति, शोभने माले इति प्रगृह्यसंज्ञा अस्ति इति कृत्वा प्लुतविधानं न भवति। परिगणनं किम् इति आदौ सम्यक्तया अवगतं खलु। नाम विष्णुभूते घातयिष्यामि त्वाम् इत्यत्र परिगणितेषु अर्थेषु कोऽपि अर्थः नान्तर्भवति इति कृत्वा प्रकृते विष्णुभूते इत्यत्र तत्र प्लुतः आकारः न भवति, एतदर्थम्। ततः दीक्षितः स्वमतम् उपस्थापयति। नाम
अदूराद्धूत इति न वक्तव्यं, नाम तन्न वक्तव्यं। किन्तु पदान्तग्रहणं कर्तव्यं, तदेव पदान्तग्रहणं तु कर्तव्यं। पदान्तग्रहणं सूत्रे कृतमस्ति वा? एचो प्रक्रियस्य दूराद्धूते पूर्वस्यार्धस्य अदूरात् इति एतस्य स्थाने पदान्तग्रहणं कर्तव्यम् इति एषः कथयति। किं प्रयोजनम् इह मा भूत् भद्रं गौरिति। ओह, अत्र मूले पाठभेदं पश्यामश्चेत् भद्रं गौरिति इत्यत्र क्वचित् प्लुतविधानं दृश्यमानमस्ति, अत एव व्याख्यात्रा तत्र प्लुतविधानम् उच्यमानं वर्तते। अस्तु, तर्हि अपदान्ते नाम अपदान्ते इति वक्तव्ये, नाम पदान्ते इति वक्तव्ये तस्य फलम् एवं भविष्यति यत् भद्रं करोषि गौः इत्यत्र गौ इत्यत्र यः औकारः वर्तते सः तस्सः अपदान्तस्थः वर्तते। तत्र प्लुतः आकारादेशः न भवेत्, एवं खलु? यतः तत्र गौः इति नाम प्रथम एकवचने भवति खलु, तत्र सुप्रत्ययः परतः सर्वनामस्थानसंज्ञकः भवति, अतः स्वादिषु सर्वनामस्थाने इत्यनेन तत्र पदसंज्ञा न भवति, असर्वनामस्थाने इत्युक्तत्वात्। अतः अपदान्ते इति वक्तव्यम् इति कथयति। विष्णु नाम परिगणनं किम् इत्यस्य तु विषयः अत्र अन्तर्भूतः खलु, विष्णुभूते घातयिष्यामि त्वा। अस्तु, पुनः इदानीं व्याख्यातारं पश्यामः। ननु इदं परिगणनस्य उदाहरणम् अयुक्तं किं? विष्णुभूते घातयिष्यामि ताम्, यावता सूत्रे एव अदूराद्धूते इत्युच्यते। अतः अदूराद्धूते इति न वक्तव्यम्, अन्यार्थम् अवश्यं कर्तव्ये, अन्यार्थम् अवश्यं कर्तव्ये परिगणने तेनैव सिद्धत्वात् अधूराद्धूत इति न वक्तव्यम् इति एषः गत उदाहरणेन सह अधूराद्धूते इति न वक्तव्यम् इति एतद् विचारं योजयन् अस्ति ग्रन्थकारः। शेखरकारः किं कथयति इति वदामः, इति पश्यामः। अधूराद्धूत इति न वक्तव्यं परिगणनसत्त्वे तेनैव सिद्धत्वात् इति भावः। इदञ्च वृत्त्यनुरोधेन नाम काशिकानुरोधेन। केचन तु परिगणनेऽपि इदं कार्यमेव, अत्र अदूराद्धूतपदं न सम्बोधनमात्रोपलक्षणं, किन्तु यथा श्रुतमेवेति दूराद् आह्वानसम्बोधनविशिष्टाभिपूजितार्थे स्वागच्छ भो माणवकाग्निभूते इत्यादौ नास्यवृत्तिरिति परिगणने प्रत्याख्यानं युक्तम्। अधूराद्धूते इति न वक्तव्यम् इति अनुक्त्या भाष्यात् तथैव लाभादित्याहुः। गौरिति सावपि पदमिति पक्षे वाक्यान्तत्वाभावान्न दोषः, पदशब्देन वाक्यमपि उच्यते इति बोध्यम्। आमन्त्रिते छन्दसीति अप्राप्ते पृथ्वीकारे इदम्। अस्तु, तत्तु अग्रे। अस्तु, तर्हि दीक्षितस्य अत्र मतं वर्तते अधूरात् इत्यस्य प्रवृत्तिः न कर्तव्या इति। अपि च परिगणनविचारेण सह अदूराद्धूते इति न वक्तव्यमिति सुबोधिनीकारेण सः विचारः अत्र योजितः वर्तते। अस्तु, ततः च अप्रगृह्यस्य किम् इति तत्तु स्पष्टतया ज्ञायते एव। नाम शोभने माले इति प्रगृह्यसंज्ञकत्वं भवति इति कृत्वा प्रकृते प्लुतः आत्वेन अयं प्लुतः प्रकृते न प्रवर्तते इति भावः। इति अस्ति कश्चन विशेषः एचो प्रगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति सूत्रे। ततः प्रकृते वार्तिकं किञ्चन वर्तते, तत् पठनीयं। व्याख्याता इङ्गितं करोति आमन्त्रिते इति। मूलं पश्यामश्चेत् वार्तिकं दृश्यते आमन्त्रिते छन्दसि प्लुतविकारोऽयं वक्तव्यः, एवं खलु? तत्र
कः अर्थः वार्तिकस्य इति चेत् छन्दसि वेदविषये गम्यमाने आमन्त्रिते आमन्त्रितं नाम सामन्त्रितं च सम्बोधनस्य आमन्त्रितसंज्ञा अपि भवति खलु एवं खलु तत्र प्रकृतसूत्रविषयकः प्लुतविकारः भवति इति कथयति अग्ने अग्ना पत्नी वः इति मूले अस्ति खलु व्याख्याता कथयति आमन्त्रते आमन्त्रिते इति अप्राप्ते एव प्लुते वचनम् अग्ना इति अग्निशब्दस्य सम्बुद्धौ रूपं सामन्त्रितमिति आमन्त्रितसंज्ञा सम्यक् सम्बोधनस्य आमन्त्रितसंज्ञा भवति इति कारणात् तर्हि एषा विशिष्टा व्यवस्था अत्र वर्तते एवं किल इति एतद्वार्तिकगतः विशेषः अग्रिमं सूत्रम् अधुना वयं पठामः अग्रिमसूत्रं प्रति इङ्गितं करोति तत्र व्याख्याता तयोर्युवा मूलं पश्यामश्चेत् तयोर्युवावचि संहितायाम् इति अस्ति तत्र तयोः षष्ठीविभक्तेः द्विवचनान्तम् अस्ति युवौ इति प्रथमाविभक्तेः द्विवचनान्तम् अस्ति यच वच युवौ अचि इति सप्तम्यन्तं भवति तयोः युवावचि संहितायाम् इत्यपि सप्तमीविभक्तेः एकवचनान्तं भवति वाक्यस्य टेः प्लुतौ दात्तः इत्यतः प्लुतः इत्यनुवर्तते एवं खलु तत्र तयोः नाम कयोः इति चेत् इदुतोः गतसूत्रे ययोः चर्चा कृता नाम ए च वर्णस्य उत्तरार्धत्वेन एकारे तत्र इकारः भवति ओकारे तत्र उकारः भवति सम्यक् अतः तादृशः सूत्रार्थः अत्र लभ्यते पश्यन्तु इदुतोः यकारवकारौ स्तः यकारः भवति वकारश्च भवति अचि संहितायां नाम अचि परतः संहितायां गम्यमानायां खलु व्याख्याता कथयति नन्नु इदं व्यर्थम् इको यणचि इत्यनेनैव सिद्धम् इत्यतः आह इदुतोः असिद्धत्वादिति अस्तु सः विचारः अग्रे अस्ति वयम् आदौ उदाहरणानि पश्यामः तत्र अग्नायाशा एवं खलु अचिपरतः एषः विशेषः उच्यमानः अस्ति तर्हि कथं विग्रहः अग्ने आशा इति भवति समीचीनं तत्र आम् प्लुतविधानं तु नाम आत्वेन प्लुतविधानं तदेव एजो प्रक्रियस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ खलु अग्ना इ आशा इत्यवस्थायां तयोर्यवावचि संहितायाम् इत्यनेन सूत्रेण ई स्थाने यकारादेशः क्रियते अतः तत्र अग्न य आशा अग्न य आशा अग्नायाशा इति भवति अतः अत्रापि मम पुस्तके अग्न इति दृश्यते वस्तुतः अग्ना इति भवेत् ततः पटो आशा इत्यत्र तदेव प्लुतविधानं ततः परतः यः उकारः अस्ति तस्य प्रकृतसूत्रेण वकारादेशः पूर्वं यकारादेशः प्रकृतसूत्रेण अत्र वकारादेशः भवति अतः पट वाशा इति भवति
सम्यक् एवमेव वस्तु अत्र पटा वाशा इति खलु वक्तव्यं यतः तेन सूत्रेण अत्र आत्वमपि भवति तथा अग्ना इन्द्रम् इति चापि तत्र द्रष्टव्यम् एवं किल अग्ने इन्द्रम् इति विग्रहः भवति एचो प्रक्रियस्य दूरा इत्यादि सूत्रद्वारा पूर्वार्धस्य आत्वम् अग्ना इन्द्रं यत्त्वं प्रकृतसूत्रेण अग्ना इन्द्रं य इन्द्रम् इन्द्रम् इति च जायते समीचीनं ततः व्याख्याता किमपि कथयति वा पश्यामः नन्विदं व्यर्थम् इको यणचि इत्यनेनैव सिद्धम् इत्यतः आह इदुतोः असिद्धत्वात् तत्र कथयति मूले उक्तवान् खलु इदुतोः असिद्धत्वात् अयमारम्भः ततः पूर्वं किम् उक्तवान् मूले संहितायाम् इति अध्यायसमाप्तेरधिकारः नाम इतः आरभ्य तयोर्युवावच संहितायाम् इत्यतः संहितायाम् इति अधिकारः अध्यायस्य समाप्तिं यावत् भवति इति मनसि स्थापनीयं संहिता अपेक्षिता अग्रे अधुना पश्यामः किम् उक्तवान् इत्यतः इदुतोः असिद्धत्वात् मूले इदुतोः असिद्धत्वात् अयमारम्भः सवर्णदीर्घस्य शाकल्यस्य च निवृत्त्यर्थः वा न वा यवयोः असिद्धत्वात् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधनार्थो वा नाम इदं प्रयोजनं प्रकृते वर्तते इति भावः नाम प्रकृते यः इकारः उकारः वा वर्तते समीचीनम् अत्र पश्यन्तु इदुतोः असिद्धत्वात् इत्युक्तं खलु नाम तत्र इकारः उकारः च कथं लब्धः इति चेत् एचो प्रगृह्यस्य दूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इत्यनेन तर्हि एतत् सूत्रं तु त्रिपाद्यमस्ति इको यणचि इत्यनेन यण कथं वक्तुं शक्यते तद्दृष्टौ तु इदम् असिद्धं खलु अतः असिद्धत्वात् पुनः यत्त्ववत्त्वविधानार्थम् इदम् अयं योगः कृतः इदुतोः असिद्धत्वात् अयमारम्भः सम्यक् इत्यस्ति ततश्च सवर्णदीर्घत्वस्य शाकल्यस्य च निवृत्त्यर्थः इत्युक्तम् इदानीम् अग्न आशा सवर्णदीर्घः प्राप्नोति खलु पट आशा अग्न इन्द्र अत्र सर्वत्र सवर्णदीर्घः प्राप्नोति किञ्च शाकल्यस्य सवर्णदीर्घत्वस्य शाकल्यस्य च निवृत्त्यर्थः परन्तु अस्मिन् मते ग्रन्थकारः सन्तुष्टः नास्ति तत्र कारणमिदं यत् प्रकृते सन्धिकार्यस्य निवृत्तिः तु प्लुतप्रगृह्या अचिनित्यं प्लुतसंज्ञकाः प्रगृह्यसंज्ञकाः च ये भवन्ति ते अचिपरतः प्रकृतिभावं प्राप्नुवन्ति वा न वा अतः प्रकृतिभावद्वारैव प्रकृते सवर्णदीर्घस्य सम्प्राप्तिः न भवति खलु शाकल्यनियमस्यापि अत्र सम्प्राप्तिः न भवति खलु प्रकृतिभावः जायते खलु अतः अस्मिन् द्वितीये कारणे तत्र विशेषेण ग्रन्थकारस्य रुचिः नास्ति अतः सः सिद्धान्तान्तरम् अत्र कथयति किम् यवयोः असिद्धत्वात् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधनार्थो वा इति तदिदं सूत्रं तु अग्रे आगमिष्यति नैव इतः पूर्वं मया किञ्चिदत्र यदुक्तं प्राक्तनपङ्क्तिविषये यदुक्तं तद् किञ्चित् पुनः उच्यते
नाम इदुतोः असिद्धत्वात् अयमारम्भः इति एकः विषयः। सवर्णदीर्घत्वस्य शाकल्यस्य च निवृत्त्यर्थः। तत्र सवर्णदीर्घस्य निवृत्त्यर्थः नाम सवर्णदीर्घत्वं न भवतु इति यदुक्तं खलु, तस्य निवृत्तिः तु प्लुतप्रगृह्य अचिनित्यम् इत्यनेनैव खलु भवति, प्रकृतिभावः भवति। परन्तु तत्रापि इदमपि समाधानं सम्यक् नास्ति। कुतः? यतः तत्र सवर्णदीर्घत्वस्य निवृत्तिः तु प्रकृतिभावेनैव भविष्यति। तर्हि तत्र कारणान्तरं कथयति किं? शाकल्यस्य च निवृत्त्यर्थः। शाकल्यविधिः कः? इको सवर्णे शाकल्यस्य ह्रस्वश्च इति। नाम एतेन ह्रस्वसमुच्चितस्य प्रकृतिभावस्य प्रवृत्तिः यथा न स्यात् तदर्थं प्रकृते यत्वस्य वत्वस्य च विधानं कर्तव्यम् इति कारणान्तरम् उच्यते। परन्तु अस्मिन् कारणे अपि सन्तुष्टः नास्ति ग्रन्थकारः। यतः प्रकृते यणमात्रस्य विधानाय प्रकृतसूत्रस्य अपेक्षा अस्ति इति नास्ति। कुतः? यतः इको सवर्णे शाकल्यस्य ह्रस्वश्च प्रकृतसूत्रे एव इकः प्लुतपूर्वस्य यणादेशो वक्तव्यः सवर्णदीर्घशाकल्यनिवृत्त्यर्थम् एतादृशवचनकरणेनैव यणः प्रवृत्तिः भवति। अतः प्रकृतसूत्रस्य अपेक्षा एव नास्ति। अतः वस्तुतः अत्र अग्रिमायाः पङ्क्तेः अवगमनार्थम् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इति सूत्रस्य अर्थः अनिवार्यतया ज्ञातव्यः। यद्यपि तत् सूत्रम् अग्रे आगमिष्यति। उदात्तयणः स्वरितयणः च परस्य अनुदात्तस्य स्वरितः आदेशः भवति इति। उदात्तस्थाने स्वरितस्थाने च यः यण ततः परस्य अनुदात्तस्य स्वरितः स्यात्। अभ्यभिः स्वरितस्य यणः खलप्याशा इति तत्र पठिष्यते अग्रे। तर्हि तत्र प्रयोजनमिदमुच्यते। किं? पश्यन्तु मूले व्याख्यायामपि प्रवेक्ष्यामः, व्याख्यातारमपि पश्यामः। परन्तु मूले पश्यन्तु। यवयोः असिद्धत्वात् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधनार्थो वा अन्ततः इदं कथयति। नाम तयोर्युवावचसंहितायाम् इत्यनेन यकारादेशः वकारादेशः च क्रियते। इदं कार्यं त्रैपादिकं वर्तते। उदात्तस्वरितोर्यणः स्वरितोऽनुदात्तस्य इति सूत्रं प्रति अस्य असिद्धत्वं भवति। कस्य? तयोर्युवावचसंहितायाम्। अतः अनिष्टस्य यणस्वरस्य प्राप्तिः स्वयमेव भवति खलु। तद्दृष्टो अयं यकारः वकारः वा न भवति। अतः एतदर्थम् अस्य यकारस्य वकारस्य वा विधानं यद्वर्तते तत् सार्थकं वर्तते। नाम इदं सूत्रं तत्र अपेक्षितमेव इति भावः। अयमस्ति कश्चन अत्र हेतुः। एतान् अंशान् व्याख्याता कथं प्रस्तुवन्नस्ति इति वयम् अग्रे अधुना पश्यामः। तत्र कथयति इदुतोरसिद्धत्वादिति। ननु सिद्धः प्लुतः स्वरसन्धिषु कथं ज्ञायते? प्लुतप्रगृह्या अचि इति प्रकृतिभावविधानात् यस्य हि विकारः प्राप्तः तस्य प्रकृतिभावो विधेयः। प्लुतस्य असिद्धत्वेन तस्य स्वरसन्ध्याख्यो विकारः प्राप्नोति। अस्तु प्लुतः सिद्धः। किमायातम् इदुतोः? उच्यते प्लुतकरणे यत्कार्यं तत् स्वरसन्धिषु सिद्धम् इति सामान्येन ज्ञापकम् आश्रयिष्यते। ततश्च इदुतोः अपि सिद्धत्वात् सिद्धः एव यणादेशः। अतः आह सवर्णदीर्घत्वस्येति। यदीदं नाम मूले उक्तं खलु सवर्णदीर्घत्वस्य शाकल्यस्य अस्यापि विचारः क्रियते। यदीदन्नोच्येत अग्न इन्द्रं पट उदकम् इत्यत्र षाष्ठिकं यणादेशं बाधित्वा सवर्णदीर्घः स्यात्। अग्न याशेत्यादौ च इको सवर्णस्य शाकल्यस्य ह्रस्वश्च इति प्रकृतिभावः स्यात्। तद्बाधनार्थमिदं वक्तव्यमेव। किं? तयोर्युवावचसंहितायाम्। ननु च तन्निवृत्तये यत्नान्तरम् अस्ति। किं?
तत्प्लुतस्य यणादेशो वक्तव्यः सवर्णदीर्घनिवृत्त्यर्थः शाकलनिवृत्त्यर्थश्च तच्चावश्यकं वक्तव्यं। यः इक् प्लुतपूर्वः न च प्लुतविकारः भो इ इन्द्रं भो इ इन्द्रं गायतीत्यत्र भो शब्दस्य छान्दसः प्लुतः ततः परस्य इकारस्य निपातत्वात् प्रकृतिभावे प्राप्ते तं बाधित्वा यणादेशः। तदेवं तस्यावश्यं कर्तव्यत्वेन एव यणासिद्धे अत आह यवयोरिति। मूले या पङ्क्तिः अन्ततः सिद्धान्ततः च स्वीकृता अस्माभिः। यवयोः असिद्धत्वात् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य बाधनार्थो वा तत्र कथयति। यणः स्वरेति इति अग्रे कथयिष्यति। भवतु पश्यामः। यवयोरिति तथा चोक्तं वृत्तिकृता नाम वृत्तिकारस्य अत्र मतानि उपस्थापयति। किन्तु यणा भवति न सिद्धं यवा विदुतोर्यदयं विदधाति तौ च मम स्वरसन्धिषु सिद्धौ शाकलदीर्घविधी तु नित्यर्थौ। एवं खलु। इक च यदा भवति प्लुतपूर्वः तस्य यणं विदधात्यपवाद्यं तेन तयोश्च न शाकल्यदीर्घौ यणस्वरबाधनमेव न हेतुः अयमर्थः। नाम तस्य वृत्तिकर्तुः कर्तुः अर्थं बोधयति। इको यणचि इति यणादेशेन किं रूपं प्रसिद्ध्यति। यतोऽयमाचार्यः ईदुतोर्युवौ विदधाति तौ चेदुतौ स्वरसन्धिषु सिद्धौ ममेति सूत्रकारेणैकीभूतस्य वचनम् एवञ्च उदिते परिहरति। शाकलदीर्घविधि तु निवर्त्यौ इति शाकलस्येदं शाकलं कण्वादिभ्यो गोत्रे इत्यण। एतत् सर्वमपि तत्र नाम वृत्तिकर्तुः विषये उच्यमानमस्ति। पुनश्चोदयति इक च यदेति वार्तिककारोऽपि इकः प्लुतपूर्वस्य यणं विदधाति स च प्रकृतिभावस्य एव शाकलदीर्घविध्योरपवादः। ततश्च तेनैव यणा एतयोरपि इदुतोः शाकलदीर्घो न भविष्यति इति नार्थ एतेन परिहरति। यणस्वरेति मूले उक्तं खलु यणस्वरितोऽनुदात्तस्य इत्येव वा। यणस्वरबाधनार्थत्वमेव हेतुः सूत्रारम्भस्य इति। नाम अन्ततः स्वरितोर्यणः उदात्तस्वरितोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधनार्थं तयोर्युवावचसंहितायाम् इत्येतस्य सूत्रस्य अपेक्षा अस्ति। तन्मध्ये अन्याः अपेक्षाः उक्ताः सवर्णदीर्घत्वस्य शाकल्यस्य च निवृत्तिः इत्यादिकं। परन्तु तासां तु निवृत्तिः प्रकारान्तरेणापि भवितुमर्हति। सूत्रस्य वस्तुतः प्रयोजनं प्रकृते उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यस्य बाधः यथा स्यात् तदर्थं वर्तते इति भावः। समीचीनम् इति अस्ति प्रकृते कश्चन विशेषः। इतोपि सूक्ष्मतया अवगमनं तु चिन्तनाधीनमेव। समीचीनं। वयम् इदानीम् अग्रिमं सूत्रं प्रविशन्तः स्मः। तत्र व्याख्याता इङ्गितं करोति। मतु मूलं पश्यामश्चेत् मतु वसोरुसम्बुद्धौ छन्दसि इति अस्ति सूत्रं। तत्र मतु वसोः इति षष्ठीविभक्तेः द्विवचनान्तं रु इति लुप्तप्रथमाकं सम्बुद्धौ इति सप्तम्यन्तं छन्दसि इत्यपि छन्दस् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं पदं भवति। समीचीनं। मतुश्च वश्च मतुवसौ इत्येवं प्रकृते विगृह्यते। एवम् इतरेतर योगद्वन्द्वः भवति। कथयति मूले स्वयमेव कथयति किम् रु इति अविभक्तिको निर्देशः। एवं खलु अविभक्तिकाः अपि निर्देशाः क्रियन्ते किल सूत्रकारेण। नायं नूतनः विषयः अस्मभ्यम्। अग्रे कथयति अनुबन्धपरित्यागेन सकारान्तस्य वस् इत्यस्य मतुपासः द्वन्द्वः। मतुवसो नाम
सकारान्तस्य वस् इत्यस्य मतुपा सह सम्बन्धः वर्तते। अनुबन्धपरित्यागेन सकारान्तस्य वस् इत्यस्य मतुपा सह सम्बन्धः। अस्तु, अल्पाच्तरस्य अपि सौत्रः परनिपातः। अल्पाच् वस् इत्येव अस्ति खलु, अतः सौत्रः एव परनिपातः भवेत्, अन्यथा अल्पाचरम् इत्यनेन पूर्वम् अस्य निपातः भवेत्। अस्तु, मतुपा सह द्वन्द्वः इति पूर्वं मया सम्बन्धः इति उक्तं चेत् क्षन्तव्यः। अनुबन्धपरित्यागेन सकारान्तस्य वस् इत्यस्य मतुपा सह द्वन्द्वः प्रकृते भवति। द्वन्द्वे सत्यपि अल्पाच्तरस्य परनिपातः तु सौत्रः भवति इति भावः। सम्यक्। आम्, प्रकृते कः सूत्रार्थः इति चेत् मूले द्रष्टव्यं। मत्वन्तस्य वस्वन्तस्य च रुः स्यात्। मत्वन्तं यत् पदं वस्वन्तं च यत् पदं तस्य रुः इति भवति। पदम् इति वक्तव्यं वा न वा इति द्रष्टव्यम्। अस्तु, प्रातिपदिकमेव स्यात् इति चिन्तयामि। उदाहरणे इतोपि स्फुटीभविष्यति। आम्, ततः पूर्वं किं कथयति? अलोन्त्यस्य इति परिभाषया नकारस्य स्थाने इदं रुत्वं भवति। अयञ्च नकारः मत्वन्तस्य शब्दस्य वस्वन्तस्य च शब्दस्य प्रायः नुमा लभ्यते उक्तिचां सर्वनामस्थाने इत्यनेन, अतः तद् अग्रे द्रष्टव्यम्। समीचीनं। तर्हि मरुत्व इति तत्र मन्त्रांशः अस्ति खलु। इन्द्र मरुत्व इह पाहि सोमं। मरुत्व इति मरुतो यस्य सन्ति इति मतुपु। सम्यक्। तर्हि मरुत् इति शब्दात् मतुप् प्रत्ययः मरुत् मत् इति भवति। कथयति? झयः इति वत्वं मकारस्य वत्वं भवति। मरुत् वत् तसौ मत्वर्थे इत्यनेन भसंज्ञाकारणात् प्रकृते मरुत् इत्यस्य तकारस्य जष्टेन तकारः न भवति। मरुत्वत् इति शब्दः सिद्धः भवति, सुप्रत्ययः भवति। तदेव कथयति अग्रे, तसौ मत्वर्थे इति भत्वा जष्पन्न। सम्यक्। अतः मरुत्वत् स नुमागमः मरुत्वन् तस हल्ङ्याजन सोर्लोपः संयोगान्तस्य लोपः इति तकारस्य लोपः नकारस्य मतु वसोरु सम्बुद्धौ छन्दसि इत्यनेन रुत्वं भवति। मरुत्वर् इह मन्त्रांश इह अस्ति खलु अग्रे, अतः तत्र मरुत्वर् इत्यत्र अयं रकः अस्ति, अयं रेफः रु इति अस्ति। अतः प्रकृते भो भगो अगो अपूर्वस्य योषी इत्यनेन अस्य रु इत्यस्य स्थाने यत्त्वं भवति। लोपशाकल्यस्य इत्यनेन लोपः भवति। मरुत्व इह गुणः तु न भवति असिद्धत्वात्। सम्यक्। वस्वन्तस्य उदाहरणं पश्यामः। हरि वो मेदिनं त्वा। व्याख्याता कथयति हरि वो मेदिनम् इति हरयो विद्यन्ते यस्य इति मतुपु। हरि मत् छन्दसीरः इत्यनेन मकारस्य वत्वं भवति। व्याख्याता कथयति पश्यन्तु। हरिच्छब्दात् सम्बुद्ध्येकवचने उगितिचाम् इति नुम्। अस्तु अस्तु, अग्रिमां प्रक्रियां कथयति। तर्हि हरिवत् इति सिद्धं खलु। उगितिचां सुप्रत्ययः उगितिचां सर्वनामस्थाने इत्यनेन नुमागमः। हरिवन्नत् स् हल्ङ्याजन सोर्लोपः नकारस्य तकारस्य संयोगान्तलोपः अलोन्त्यस्य इति परिभाषया मतुवसोरु सम्बुद्धौ छन्दसि इत्यनेन हरिवन् इत्यत्र न स्थाने रु आदेशः। रु इत्यस्य र अवशिष्यते। हरिवर्। अग्रे मेदिनम् इति अस्ति इति कृत्वा हसिज इत्यनेन सूत्रेण रु इत्यस्य स्थाने उ भवति, गुणः भवति। हरि वो मेदिनम् इति रूपं सिद्धं भवति। व्याख्याता कथयति हल्ङ्यादिलोपे संयोगान्तलोपे च कृते नकारस्य रुः संयोगान्तलोपो रुत्वे सिद्धो वक्तव्यः इति वचनात् हसिज इत्युक्तं। हसिज इति प्रवृत्तिः भवति इति भावः। प्रसङ्गादाः नाम प्रसङ्गकारणात् प्रकृते षष्ठं सूत्रम् उच्यमानं वर्तते। षष्ठाध्यायस्थं सूत्रम् अग्रे उच्यमानं वर्तते। सूत्रं पठामः। दाश्वान् इति मूले द्रष्टव्यं।
दाश्वान् साह्वान् मीढ्वांश्च इति भवति सूत्रम्। सम्यक्। तत्र दाश्वान् इति प्रथमान्तं भवति, साह्वान् इति प्रथमान्तं भवति, मीढ्वान् इति च प्रथमान्तं भवति, च इति अव्ययपदं भवति। प्रसङ्गवशात् षष्ठाध्यायस्य सूत्रम् अत्र उक्तं वर्तते। एते क्वस्वन्ता निपात्यन्ते इत्युक्तं मूले, नाम क्वसु प्रत्ययान्ताः एते शब्दाः अत्र निपात्यन्ते इति भावः। तर्हि तत्र दाश्वान् इति भवति। अग्रे तु मीढ्वस्तोकायतनयाय मीढ्वान् इति शब्दविषये कथयन् अस्ति। ततः पूर्वम् उदाहरणद्वयमस्ति खलु, दाश्वान् इति। दाश्रुदाने इति धातुः भवति, ततः लिटः स्थाने क्वसुश्च इति क्वसु इति प्रत्ययः भवति, तस्य वस् इति अवशिष्यते। दाश् वस् द्वित्वादिकम् अभ्यासंज्ञा हलादिशेषादि कार्यैः अत्र भवितव्यमासीत्, परन्तु दाश्वान् साह्वान् मीढ्वांश्च इत्यनेन निपातनादेव प्रकृते तानि कार्याणि न जातानि। वस्वेगाजातकसमिति ईडागमः अपि तत्कारणादेव प्रकृते न भवति। सम्यक्। ततः दाश्वस् इति प्रातिपदिकं जायते, ततः विभक्तिकार्ये कृते प्रथमविभक्तेः एकवचने दाश्वान् इति रूपं भवति। एवमेव साह्वान् शहमर्षणे सः धातोः वस् इति भवति। द्वित्वादिकार्याणि न भवन्ति, निपातनवशादेव अत्र साह्वान् इति रूपं सिद्धं भवति। ततः अग्रे कथयति मीढ्वस्तोकाय तनयाय इत्यस्ति। तर्हि प्रकृते मीढ्वान् इति प्रयोगः साधितः वर्तते खलु। तत्र मिहसेचने इति भवति। मीढ्वस् इति प्रातिपदिकं सिद्धं भवति। तत्र मीढ्वान् इति प्रथमविभक्तेः एकवचने भवति। मीढ्वस्तोकाय इति प्रायः तोकशब्दे परतः मीढ्वस् इति न मीढ्वस् तोके अनयोः समासः वर्तते प्रकृते इति भाति। मीढ्वस् इति मूलशब्दः वर्तते खलु, तस्य प्रथमविभक्तेः एकवचने मीढ्वान् इति भवति। वेदस्य वाक्यं प्रकृते उद्धृतं वर्तते, किं मीढ्वस्तोकाय तनयाय इति। सम्यक्। अत्र वार्तिकं किञ्चन पठ्यते, किं वन उपसङ्ख्यानं। तत्र कथयति च मूले किं क्वनि वनिपोः सामान्यग्रहणं, क्वनिप् अपि च वनिप् इत्यनयोः प्रत्यययोः प्रकृते सामान्यतया ग्रहणं कर्तव्यमिति भावः। नाम प्रकृते क्वनिप्रत्ययस्य वनिप्रत्ययस्य च सामान्येन ग्रहणं वन इत्यनेन कर्तव्यं। वनः उपसङ्ख्यानं, वनः इति तत्र षष्ठ्यन्तं वर्तते इति भावः। व्याख्याता कथयति अनुबन्धनिर्देशात् तदनुबन्धकपरिभाषायाः अनुपस्थानात् क्वनिपोऽपि ग्रहणं। वस्तुतः अनुबन्धनिर्देशः तु वार्तिकेन कृतः वर्तते खलु। क्वनिपः वन् इति अवशिष्यते, वनिपः अपि वन् इति अवशिष्यते, अतः अनुबन्धनिर्देशः तु न दृश्यते। अतः अनुबन्धनिर्देशाभावात् इति वक्तव्यं वा इति व्याख्यात्र। अनुबन्धनिर्देशाभावात् अनुबन्धकपरिभाषायाः अनुपस्थानात्, नाम तस्याः अनुपस्थानं न भवति इति कृत्वा क्वनिपोऽपि ग्रहणं प्रकृते कर्तव्यम् इति मम भाति। मम चिन्तनमत्र असङ्गतं भवितुमर्हति, अतः व्याख्यातुः पङ्क्तिः एषा चिन्तनीया। सम्यक्। ततः अग्रे कथयति व्याख्याता प्रातरित्वा, परन्तु मूले कथयति खलु अनुबन्धपरिभाषा तु नोपतिष्ठते।
अनुबन्धस्य इह अनिर्देशात् एवं पश्यन्तु अत्र स्पष्टम् उक्तम् अनुबन्धस्य अत्र निर्देशः एव न कृतः वर्तते साक्षात् वनः इति पठितम् सानुबन्धकनिरनुबन्धकस्य सानुबन्धकनिरनुबन्धकयोः सानुबन्धकस्यैव ग्रहणम् इति खलु उच्यते अतः तस्याः परिभाषायाः तु अत्र प्रवृत्तिरेव नास्ति सा च परिभाषा अस्माभिः तदा तदा प्रकरणेषु पूर्वं चर्चिता एव वर्तते भवन्तः स्मरेयुः एवं किल तर्हि वस्तुतः वार्तिकस्य अस्य अर्थः कः नाम छन्दसि वन् इत्यस्यापि ऋत्वम् इत्यन्तादेशः भवति तत्र वनः अपि उपसङ्ख्यानं कर्तव्यम् इति भावः किम् उदाहरणं प्रातरित्व इति यस्त्वा यन्तं वसुना प्रातरित्वः इत्यस्ति इणः क्वनिपु इति कथयति व्याख्याता कथयति प्रातरेतीति प्रातः एति इति इणः नाम प्रातर इति उपपदे सति इण धातोः अन्येभ्यो उपदृश्यते इति क्वनिपु क्वनिपु इति प्रत्ययः भवति प्रातर वन् एवं प्रातर वन् प्रातर इ वन् क्षन्तव्यं प्रातर इ वन् प्रातरि वन् ह्रस्वस्य पितिकृतुक् इति तुगागमः प्रातरित्वन् इति जायते तदाह इणः क्वनिपु इति प्रातरित्वन् इति शब्दः अस्ति तस्य तदेव ऋत्वं भवति नकारस्य ऋत्वं भवति रेफः अवशिष्यते रेफस्य सस्य ऋत्वविसर्गे सति प्रातरित्वः इति प्रयोगः तत्र सिद्धः भवति इति विशेषः वार्तिके अयं विशेषः अत्र अवगन्तव्यः अग्रिमं सूत्रं पश्यामः सूत्रं वर्तते उभयथरक्षु उभयथा इति प्रथमं पदम् अव्ययरूपं ऋक्षु इति सप्तम्यन्तं सप्तमी विभक्तेः बहुवचनान्तं भवति ऋच् इति शब्दस्य मतुवसो ऋसम्बुद्धौ छन्दसि रुप्रकरणं पठन्तः स्मः भृशम् अयं रुप्रकरणम् इदं रुप्रकरणम् अस्माभिः भृशं स्मृतम् अनुवृत्त्यादि दृष्ट्या सन्धिपठनसमये मतुवसो ऋसम्बुद्धौ छन्दसि इत्यतः रु इति अनुवर्तते नश्छव्यप्रशान् इत्यतः नः छवि इति च अनुवर्तते पुनः खय्यम्परे इत्यतः अम्परे इति अनुवर्तते पदस्य संहितायाम् इत्यनयोः च अधिकारः प्रकृते वर्तते कः सूत्रार्थः कथयति अम्परे छवि नकारस्य रुर्वा व्याख्याता कथयति नश्छव्यप्रशान् इति वर्तते तेनैव प्राप्ते विकल्पार्थं वचनं पशूंस्तांश्चक्रे इति अस्ति पशून् तान् इति स्थिते नस्य रुः पशु रु चक्रे पशु तान् पशुरु तान् पूर्वत्र अत्रानुनासिकस्य इति वानुनासिकः विकल्पेन अनुनासिकत्वं भवति उत्तरत्र तु आतोटिनित्यम् इति अनुनासिकः रेफस्य विसर्गः तस्य विसर्जनीयस्य सः इति सत्वं नाम सकारादेशः भवति इति भावः अतः पशूंस्तांश्चक्रे इति पशून् इति अनुनासिकयुक्तः अपि एकः प्रयोगः भवति ततः पशूंस्तांश्चक्रे इति अनुसारयुक्तः अपि अपरः प्रयोगः अत्र अवगन्तव्यः इमानि सन्धिकार्याणि सर्वाणि अपि सन्धिप्रकरणे अस्माभिः सुष्ठुतया पठितानि वर्तन्ते अग्रिमं सूत्रं पठिष्यते ततः अत्र व्याख्यात्रा यद् उक्तम् उत्तरत्र तु आतोटिनित्यमिति अनुनासिकः रेफस्य विसर्गः आतोटिनित्यम् इति पठित्वा इतोपि अत्र स्पष्टता भविष्यति समीचीनम् इति एतावत् पर्यन्तम् एव अद्य पठामः अद्यतनपाठम् अत्रैव उपसंहरामः अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः मङ्गलं कुर्मः
ಮುನಿತ್ರಯನ್ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ ಶ್ರೌತ್ರಾರ್ಹಂತಿ ಚಣಿರ್ಗುಣ್ಯೈರ್ಮಹರ್ಷಿಭಿರಹರ್ದಿವಂ ತೋಷ್ಟುಯ್ಯಮಾನೋऽಪ್ಯಗುಣೋ ವಿಭುರ್ವಿಜಯತೇತರಾಂ एवञ्च वैदिकी प्रक्रिया इत्याख्यस्य प्रकरणस्य अस्माकं क्रमे तत्र अष्टमस्य अध्यायस्य अस्माकं क्रमे चतुर्थ एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।